ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणस्य अपत्याधिकारप्रकरणे भवामः। अस्य प्रकरणस्य 27 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः चतुष्पाद्भ्यो ढञ् इति सूत्रस्थः विचारः, ढेलोपोकद्रुवाः इति सूत्रस्थश्च विचारः आदौ कृतः। तत्र चतुष्पाद्वाचकाः ये शब्दाः भवन्ति तेभ्यः अपत्यार्थे ढञ् प्रत्ययः भवति। अपि च कद्रूभिन्नस्य उवर्णन्तस्य भस्य लोपः भवति ढे परतः, अतः कामण्डलेयः इत्यादीनि रूपाणि तत्र दृष्टानि। कमण्डलुशब्दः चतुष्पाद्जातिविशेषे भवति इत्यपि अस्माभिः तत्र दृष्टम्। ततश्च अग्रिमं सूत्रम् अस्माभिः पठितं गृष्ट्यादिभ्यश्च इति। गृष्ट्यादिगणपठितेभ्यः ढञ् प्रत्ययः भवति, स च ढञ् अण्ढकोः अपवादो भवति इति अस्माभिः तत्र सूत्रार्थः दृष्टः। गार्ष्टेयः इति उदाहरणं साधितम्। ततः च परं गृष्ट्यादिगणे अन्तिमः यः शब्दः मित्रयुशब्दः, तं मित्रयुशब्दमादाय अस्माभिः विमर्शः आरब्धः। तत्र आदौ मित्रयु इत्यस्मिन् शब्दे यु इत्यस्य स्थाने इयादेशप्राप्तिविधायकं सूत्रम् अथवा इयादेशप्राप्तिः येन सूत्रेण भवति तत् सूत्रम् अत्र प्रसङ्गव्याजेन पठितं। केकयमित्रयुप्रलयानां यादेर्यः इति। अस्य सूत्रस्य यद्यपि मूले उदाहरणानि नोक्तानि तथापि अस्माभिः तेषां सूत्रस्य उदाहरणानां स्पष्टता अत्र कृता। तानि च उदाहरणानि प्रकृते व्याख्यात्रापि अस्माकं पुरतः उपस्थापितानि। अस्माभिः सूक्ष्मतया तेषु उदाहरणेषु अपि चिन्तनं कृतं। परन्तु मित्रयुशब्दस्य तत्र ढे प्रत्यये परतः अयं यादेः यु इति भागस्य तत्र इयादेशः नेष्टः। अयम् इयादेशः नेष्टः इति कृत्वा एव तत्र अस्माभिः मैत्रेयशब्दनिपातनसूत्रं, मैत्रेयशब्दस्य निपातनं यस्मिन् सूत्रे स्यात् तत् सूत्रम् आरब्धं वर्तते। तच्च सूत्रं दाण्डिनायन हास्तिनायनाथर्वणिक जैमाशिनेय वाशिनायनि भ्रौणहत्य दैवत्य सारवैक्ष्वाक मैत्रेय हिरण्मयानि इति षष्ठाध्यायस्य सूत्रम् आरब्धं वर्तते। अस्मिंश्च सूत्रे अस्माभिः कतिपयानि उदाहरणानि साधितानि। तत्र दाण्डिनायन इत्यस्य रूपसिद्धिः दृष्टा, अत्र किं किं निपात्यते तद् दृष्टं। हास्तिनायन इत्यत्र किं किं निपात्यते तदपि दृष्टं। ततः आथर्वणिक इति शब्दस्यापि रूपसिद्धिः अत्र च यद्यद् निपात्यते तत्तत् सर्वमपि अस्माभिः दृष्टम्। आहत्य 11 शब्दाः अस्मिन् सूत्रे निपातिताः वर्तन्ते इति अपि अस्माभिः ज्ञातमासीत्। ततः अग्रे इदानीं वयम् अग्रे सूत्रे विद्यमानानाम् अन्येषां शब्दानां विषये तेषां सिद्धिः तत्र च किं किं निपात्यते इति अधुना द्रक्ष्यामः। एवञ्च अपत्याधिकारप्रकरणस्य
अष्टाविंशः पाठः एषः आरब्धः भवति। दाण्डिनायनादिसूत्रे अग्रिमः शब्दः भवति जैह्माशिनेय इति। तत्र गतपाठस्य अन्ते अस्माभिः इत्थं तत्र आथर्वणिकशब्दविषये पठितमासीत् खलु, अतः अन्तिमाः पङ्क्तयः इत्थमासन्। गतपाठस्य अन्ते अथर्वणा प्रोक्तः ग्रन्थः उपचाराद् अथर्वा तमधीते आथर्वणिकः वसन्तादित्वा ठक् निपातनाट्टिलोपः निपातनान्नटिलोपः इतः अग्रे पठनीयमस्ति। तर्हि जैम्हाशिनशब्दविषये जैम्हाशिनाय इति शब्दविषये कथयति। तत्र प्रयोगः साधनीयः अस्ति अस्माभिः। जैम्हाशिनेयः जैम्हाशिनाय इति न जैम्हाशिनेय इति प्रयोगः साधनीयः वर्तते। तर्हि तत्र कथयति जिह्माशिनो अपत्यं। जिह्माशी कश्चन वर्तते, तस्य अपत्यं नकारान्तः अत्र शब्दः भवति जिह्माशिन् इति। तर्हि जिह्माशिनः अपत्यं कः भवति? जैह्माशिनेयः इति भवति। रूपं किं साधनीयं? जैह्माशिनेयः इति कथयति। शुभ्रादित्वा ढक्, शुभ्रादिभ्यश्च सूत्रं पठितं खलु, तेन सूत्रेण ढक् प्रत्ययः भवति। जैह्माशिन् ढ जिह्माशिन् ढ आदिवृद्धिः। जैह्माशिन् ढ ए आदेशः, जैह्माशिन् एय। अत्र नस्तद्धिते इत्यनेन नान्तस्य जैह्माशिन् इत्यस्य टिलोपस्य प्राप्तिः जाता। इन् इति अस्ति खलु तत्र अन्ते नान्तत्वम् अस्य पदस्य वर्तते, किञ्च भत्वमपि अस्ति एव, अतः लोपः स्यात्। अतः तत्र उच्यते निपातनान्नटिलोपः। नाम सूत्रे जैह्माशिनेय इति शब्दस्य निपातनवशादेव अत्र टिलोपः न भवति इति। समीचीनम्। इति जैह्माशिनेय इति शब्दे विशेषः। इदानीम् अग्रिमः शब्दः कः वर्तते तं शब्दं पश्यन्तु। मूलसूत्रे अग्रिमः शब्दः वर्तते वाशिनायनिः, वाशिनायनि इति शब्दः। तर्हि अस्य शब्दस्यापि अधुना अस्माभिः रूपसिद्धिः कर्तव्या वर्तते। किं किञ्च अत्र निपातितं वर्तते तद् द्रष्टव्यं वर्तते। तत्र कथयति वाशिनः अपत्यं वाशिनायनिः इति। तत्र कथयति उदीचां वृद्धात् प्राचां भिन्बहुलं नैव उदीचां वृद्धादगोत्रात् एवं भवति समग्रं सूत्रम्। एतेन सूत्रेण भिञप्रत्ययः। समीचीनं। तर्हि का स्थितिः जायते? वाशिन् एवं खलु, मूलप्रातिपदिकं नकारान्तं भवति। वाशिन् इत्यस्मात् भिञ इति प्रत्ययः भवति। फकारस्य आयन्नादेशः आदिवृद्धिः पर्जन्यवल्लक्षणप्रवृत्त्या। वाशिन् आयन् इ, वाशिन् आयनि। इदानीं वाशिन् आयनि इत्यवस्थायाम् अत्रापि टिलोपप्राप्तिः जायते नस्तद्धिते इत्यनेन, परन्तु निपातनवशात् टिलोपः न भवति। अतः व्याख्याता कथयति निपातनान्नटिलोपः। निपातनवशादेव अत्र टिलोपः न भवति इत्यर्थः। समीचीनम्। अग्रे कथयति। अग्रिमः शब्दः कः वर्तते तद् द्रष्टव्यम्। भ्रौणहत्या इति अग्रिमः शब्दः।
ततः अग्रे धैवत्य इति शब्दः च वर्तते। कथयति भ्रूणहन् धीवन् एतयोः भावे श्यै, नाम शब्दद्वयस्य व्यवस्थां युगपत् कथयन् अस्ति एषः व्याख्याता। किं तत्र उक्तम्? भ्रूणहन् मूलशब्दः नकारान्तः, भ्रूणहन्, अपि च धीवन् इति। एतयोः भावार्थे श्यैं प्रत्ययः भवति। गुणवचनब्राह्मणादिभ्यः कर्मणि श्यैं च इत्यादि विधानं तत्र भवति। भावे श्यैं प्रत्ययः विधीयते। अतः एकम् आदौ प्रथमं साधयामः। भ्रूणहन् श्यैं, श्ययः य अवशिष्यते, आदिवृद्धिः। भ्रूणहन् य, समीचीनम्। एवमेव धीवन् इत्यत्रापि धीवन् श्यैं, श्ययः य अवशिष्यते, तद्धितेष्वचामादेः इत्यनेन आदिवृद्धिः। धैवन् य, तर्हि प्रयोगद्वयेपि स्थितिः का? भ्रूणहन् य, धैवन् य, समीचीनम्। कथयति अग्रे नकारस्य तकारश्च निपात्यते इत्युच्यते। भ्रूणहन् इत्यत्र यः नकारः, धीवन् इत्यत्र च यः नकारः, तस्य नकारस्य नाम प्रयोगद्वयेपि विद्यमानस्य नकारस्य तकारादेशः निपात्यते। अतः भ्रूणहत् य, भ्रूणहत्य। ततः तत्र धैवत् य, धैवत्य इति तत्र शब्दः सिद्धः भवति। अतः निपातनवशात् तत्र नकारस्य तकारादेशः भवति इति। इदानीम् अग्रे अत्र समुचितम् अवसरं दृष्ट्वा व्याख्याता कञ्चन विशिष्टं महत्त्वपूर्णं च विचारं कथयन्नस्ति। यद्यपि इदानीं व्याख्यात्रा प्रस्तूयमानः विचारः तत्र मूले नोक्तः वर्तते, एवं खलु? तथापि अयं विचारः महत्त्वपूर्णः वर्तते, यतः काचित् विशिष्टा परिभाषा अत्र चर्चिता भविष्यति। अग्रे च यदि मूले क्वचित् सा परिभाषा उक्ता स्यात् तर्हि अस्माकं तत्र सरलता भविष्यति। अस्तु, तर्हि अग्रिमस्य विचारस्य अवगमनाय भ्रूणहत्य धैवत्य इत्यत्र अस्माभिः किं निपातितं, कथञ्च अनयोः उभयोः अपि रूपसिद्धिः जाता इति ज्ञानं वर्तते आवश्यकम्। समीचीनम्। अस्तु, तर्हि अग्रे इदानीं विशिष्टं विचारं पठामः, शृणुमः। किं कथयति पश्यन्तु। न च हनस्तो चिण्णलोः इत्यनेन एव तकारः सिद्धः इति शङ्क्यम्। क्व तकारः सिद्धः इति चेत् भ्रूणहत्य धैवत्य इति इत्यत्र इति प्रयोगद्वये तत्र नाम हन् धातोः प्रसङ्गः यस्मिन् प्रयोगे वर्तते, कस्मिन् प्रयोगे वर्तते? भ्रूणहत्य इति। तत्र हन् धातोः यः नकारः, तस्य नकारस्य तकारादेशः हनस्तो चिण्णलोः इत्यनेन एव सूत्रेण भवितुं खलु अर्हति इति तत्र पूर्वपक्षिणा उच्यते। तस्य कृते उच्यते तथा न शङ्क्यं, तथा न भवति भोः इति। तदर्थम् इदानीम् अस्माभिः अग्रे पठिष्यमाणस्य सूत्रस्य अत्र किञ्चित् तत्र नाम
हनस्थो चिण्णलोः इत्यस्य अर्थः सामान्येन भवति ज्ञातव्यः। किं कथयति? हन्तेः तकारान्तादेशः स्यात्, नाम हन् इति धातुः यः वर्तते तस्य तकारान्तादेशः भवति कदा? चिण्णल्वर्जे ङिति इति। नाम ङित् प्रत्ययः णित् प्रत्ययः यदि परतः न भवति एतत् प्रत्ययद्वयं वर्जयित्वा, खलु ङिति णिति प्रत्यये परतः चिण्णलौ वर्जयित्वा इति कथयति। इति अर्थः वर्तते कस्य? हनस्थो चिण्णलोः कथयति। तत् काशिकाकारः सूत्रार्थं कथयति। हनः नाम हन् धातोः तकारादेशः भवति ङिति णिति प्रत्यये परतः। सत्यं, ङिति णिति ङितः णितः च वर्जनं नास्ति, तौ तु परतः अपेक्षितौ, नाम परतः ङित् प्रत्ययः भवतु अथवा णित् प्रत्ययः भवतु। परन्तु णित्सु चिण् न भवतु परतः, न च णल् भवतु परतः इति हनस्थो चिण्णलोः इति सूत्रस्य अर्थः वर्तते। समीचीनम्। एवं तर्हि यद्यत् प्रकृते हनस्थो चिण्णलोः इत्यस्य सूत्रस्य अपेक्षितं तद् भ्रूणहन् श्ञै इत्यवस्थायाम् अस्ति एव खलु। भ्रूणहन् इत्यत्र हन् धातुना एव उपपदसमासं विधाय भ्रूणं हन्ति भ्रूणहन् इत्यादि विग्रहं दृष्ट्वा भ्रूणहन् इति प्रातिपदिकं निर्मितम् अस्ति एव खलु। अतः अत्र भ्रूणहन् इत्यस्य हन् इत्यस्य नकारस्य तकारादेशः कथं न स्यात्? नकारस्य तकारादेशः हनस्थो चिण्णलोः इत्यनेन सूत्रेण कुतः न स्यात्? भवेदेव खलु इति शङ्कां करोति पूर्वपक्षी। तस्य कृते उच्यते तथा न शङ्क्यं भोः, तथा न भवति इति। कुतः न भवति, किं कारणम् इति चेत् तत्र अग्रे उच्यते, परिभाषा एव उच्यते। किं? धातोः कार्यम् उच्यमानं तत्प्रत्यये भवति इति परिभाषया, इति काचित् परिभाषा वर्तते। समीचीनम्। अस्याः परिभाषायाः अर्थः कः पश्यन्तु। धातोः कार्यम् उच्यमानम् अर्थात् धातुम् उद्दिश्य यत् कार्यं विहितं भवति अथवा यत् कार्यं क्रियते, नाम धातोः यत् कार्यम् उच्यमानं भवति, यत् कार्यं विधीयमानं भवति, तत् तदैव भवति यदि धातुम् उद्दिश्य विहितः प्रत्ययः परतः भवति। प्रकृते इति नाम एषः अर्थः अस्माभिः परिभाषायाः पठितः। नाम धातोः कार्यं किमपि, यथा अत्र धातोः किं कार्यं वर्तते, हन् धातोः तकारादेशः, तदा एव भवति यदि तस्मात् शुद्धादेव धातोः सः प्रत्ययः कृतः भवति। अर्थात् धातुम् उद्दिश्य एव प्रत्ययस्य विधानं कृतं भवति। प्रकृते तु हन् धातोः श्ञै प्रत्ययस्य विधानं नास्ति, तद्बुद्धौ स्थापनीयम्। प्रकृते तु भ्रूणहन् इति उपपदसमासनिष्पन्नात्, भ्रूणहन् इत्यस्मात् शब्दात् तत्र श्ञै प्रत्ययः उक्तः वर्तते। समीचीनं। तत्र भ्रूण उपपदे सति हन् धातोः क्विप् इत्यादि प्रत्ययः भवति, कृतप्रत्ययः। तत्र उपपदसमासे सति
भ्रूणहन् इति प्रातिपदिकं सिद्धं भवति, सः न धातुः। समीचीनम्। अतः तदेव कथयति इति परिभाषया हनस्तो चिण्णलोः नाम हनस्तः इति लाघवेन उक्तवान् सूत्रम् इति तत्त्वस्य नाम तकारविधानस्य धातुविहितप्रत्ययपरे एव प्रवृत्तेः नाम धातोः विहितः यत्र प्रत्ययः भवति ततः तादृशप्रत्यये परतः एव तत्र धातोः तकारादेशः भवति। यथा तत्र उदाह्रियते घातकः, तत्र हन् धातोः साक्षात् णुल् प्रत्ययः क्रियते। घातयति इत्यत्रापि हन् धातोः एव तिप् प्रत्ययः क्रियते। अत्र तु तथा नास्ति, अत्र तु हन् धातोः प्रत्ययः नास्ति, अत्र तु भ्रूणहन् इत्यस्मात् प्रत्ययः वर्तते। समीचीनम्। किमुक्तवान्? हनस्तः इति तत्त्वस्य नाम तकारविधानस्य धातुविहितप्रत्यये परे एव प्रवृत्तेः नाम धातोः एव प्रत्ययः परतः यदि विहितः भवति तदैव, अन्यथा न। प्रकृते वयं पश्यन्तः स्मः भ्रूणहन् इत्यस्मात् प्रत्ययः विहितः वर्तते इति। अग्रे कथयति इदमेव तकारनिपातनम् अस्यां परिभाषायां ज्ञापकं भवति। नाम प्रकृते दाण्डिनायन इत्यादि सूत्रे तत्र भ्रूणहत्य इत्यस्मिन् सूत्रे इत्यस्मिन् शब्दे यः तकारः निपातितः तन्निपातनम् एव अस्याः परिभाषायाः ज्ञापकः भवति इति मृजेर्वृद्धिः इत्यत्र भाष्ये स्पष्टं। नाम तस्मिन् भाष्ये एवं रीत्या तत्र ज्ञापकविषये अपि उक्तं वर्तते। कथयति तेन वार्त्रघ्नम् इत्यत्र तत्त्वं न इति। नाम वार्त्रघ्नम् इत्यस्मिन् प्रयोगे तत्र तत्त्वं न भवति इति कश्चन विचारः अत्र उक्तः वर्तते। समीचीनं। तदेव तकारविधानमेव अत्र ज्ञापकं भवति। तत् कथं ज्ञापकं भवति तत्र किञ्चित् उच्यते मया। यद्यपि अत्र तु एतावदुक्त्वा समापितवान् अस्ति व्याख्याता। वार्त्रघ्न इत्यादि प्रयोगाः सिद्धाः भवन्ति इत्यादि यद्भाष्ये उक्तं तत्तु विस्तारार्थम् अस्माभिः तत्र महाभाष्यग्रन्थः द्रष्टव्यः भवति। परिभाषेन्दुशेखरे अपि एषा परिभाषा पठ्यते तत्र शास्त्रशेषप्रकरणे तत्र 89तमी एषा परिभाषा भवति। एवं खलु। इदानीं भ्रूणहन् नाम अत्र प्रश्नः भ्रूणहत्य इत्यस्मिन् शब्दे प्रश्नः उत्पद्यते। नाम भ्रूणहन् इति स्थितौ हनस्तो चिण्णलोः इति यत् सूत्रं वर्तते तेनैव सूत्रेण तकारादेशः सिद्धः भवति खलु। यतः अस्तु कथञ्चित् भ्रूणहन् इत्यत्र नाम शुद्धात् हन् धातोः श्ञै अथवा ञित् प्रत्ययः न विहितः, परन्तु यस्मात् विहितः तस्य अन्ते हन् इति धातुः तु दृश्यते एव खलु। एवं तर्हि सूत्रेण भवितुम् अर्हति इति कृत्वा प्रकृते तकारस्य निपातनं किमर्थं कृतं क्व सूत्रे भ्रूणहत्य इत्यत्र इति प्रश्नः जायते। एवं तर्हि अयमेव तकारनिपातनं नाम भवतु। नाम तत्र नाम भ्रूणहन् इत्यत्र हन् धातोः ग्रहणं न भवितुम् अर्हति अथवा हनस्तो चिण्णलोः इत्यस्य अत्र प्रवृत्तिः भवितुं नार्हति इत्यत्र किमपि विनिगमकम् अथवा प्रमाणान्तरं नास्ति। तत्र भूतपूर्वस्थितिं पुरस्कृत्य हन् धातोः धातुत्वमादाय हनस्तो चिण्णलोः इत्यस्य प्रवृत्तिः भवितुं यद्यपि अर्हति, तथापि
अत्र सूत्रे दाण्डिनायन इति सूत्रे भ्रूणहत्य इत्यत्र तकारस्य निपातनं तकारस्य विधानं नाम हन् इत्यस्य नकारस्य तकारस्य विधानं हनस्थो चिण्णलोः इत्यनेनैव सिद्धे पुनरपि तकारस्य निपातनं यद् कृतं तद् व्यर्थं खलु इति भासते। व्यर्थं सदैव इदं निपातनम् अस्याः परिभाषायाः ज्ञापकं भवति इत्यर्थः। एवं खलु यदा तु एषा परिभाषा ज्ञापिता भवति अत्र तकारनिपातनेन तदा हनस्थो चिण्णलोः इत्यनेन सूत्रेण हन् धातुम् उद्दिश्य एवं खलु तत्र नाम हन् धातुः यः वर्तते तत्र विधीयमानः यः तकारः भवति तस्य तकारस्य प्रवृत्तिः धातोः विधीयते यदा प्रत्ययः तादृशप्रत्यये परतः एव भवति इति नियमः परिभाषया क्रियते। एवं खलु भ्रूणहत्यम् इत्यत्र तु यः शैं प्रत्ययः विहितः सः शैं प्रत्ययः प्रातिपदिकात् विहितः वर्तते, धातोः न विहितः वर्तते। अतः एव तत्र हनस्थो चिण्णलोः इत्यस्य सूत्रस्य अत्र प्रवृत्तेः सम्भवः नास्ति, तत्सूत्रमत्र प्रवर्तितुं न शक्नोति इति कारणादेव अत्र तकारस्य निपातनं चारितार्थ्यं भजते। समीचीनं। तेन अन्ये प्रयोगाः साधनीयाः वर्तन्ते इति तु तत्र उक्तमेव, नाम वार्त्रघ्नम् इत्यादिषु तत्त्वं न भवति, नाम तत् तकारविधानं तत्र न भवति इति। एवञ्च तत्र पश्यन्तु वार्त्रघ्न इत्यत्रापि वस्तुतः वार्त्रहन् इति भवति, तत्र हकारोत्तरवर्ती अकारः लुप्यते, हकारस्य स्थाने घकारादेशः भवति, अत्र नकारस्य तकारः न भवति। एवं खलु अत्रापि कश्चन ङित् अथवा णित् प्रत्ययः परतः भवति, तकारस्य नकारः न भवति। कुतः? यतः अत्र हन् इति धातोः प्रत्ययः न विहितः वर्तते। वार्त्रहन् इति धातोः कश्चन प्रत्ययः अत्र विहितः वर्तते। अत एव अत्र नकारस्य तकारः न भवति इति। न भवति इति कृत्वा एव, परन्तु भ्रूणहत्या इत्यत्र अपेक्षितः सः तकारः, अतः निपातनवशात् तत्साध्यते। इदमेव अत्रैव च तत्र निपातनेन तकारसिद्धिरेव अत्र अस्याः परिभाषायाः ज्ञापिका भवति। अतः तत्र हनस्थो चिण्णलोः इत्यनेन तु प्रकृते तकारस्य नकारादेशः न शङ्क्यः, अतः अस्य अत्र निपातनस्य अस्ति प्रयोजनं, परिभाषायाः ज्ञापनम्। अपि च वार्त्रघ्न इत्यादिषु रूपेषु परिभाषाबलात् तकारस्य तत् नकारस्य तकाराभावः अपि प्रयोजनं भवति। एवं रीत्या कश्चन विशिष्टः विचारः अत्र ग्रन्थकारेण अस्माकं पुरतः उपस्थापितः वर्तते। एतत् शब्दमादाय समीचीनम्। अधुना अयं विचारः अत्र श्रुतः, नूनमेव अग्रिमे प्रकरणे अथवा उदुग्रन्थेषु एतत् परिभाषा पठनवेलायां भवतां पाठकानां तत्र नितान्तं साहाय्याय इदं भविष्यति इति अहं विश्वसिमि। भवतु। एवञ्च भ्रूणहत्या दैवत्य इति शब्दद्वयविषये अपि चिन्तनम् अस्माभिः कृतम्। अग्रिमः शब्दः कः निपातितः तत् पश्यामः। अग्रिमः शब्दः सारव इति शब्दः निपातितः वर्तते। तत्र कथयति व्याख्याता, नाम कथम् अस्य सिद्धिः भवति।
सरयुवां भवं सारवम् उदकम्। सरयूः काचिन्नदी, प्रसिद्धा नदी। तस्यां यद्भवम् उदकं, यज्जलं भवति अथवा यत्किमपि भवति तत्सारवम् इत्युच्यते। तत्र भवः इत्यस्मिन् अर्थे अत्र अण् प्रत्ययः भवति। सरयू अण्। कथयति अग्रे व्याख्याता। अणि यु इत्यस्य व इत्यादेशः निपात्यते। नाम अणि परतः यु इत्यस्य स्थाने व इति आदेशः निपातितः भवति। एवं खलु? तर्हि का स्थितिः जायते? आदिवृद्धिः भवति। सरयू अण् आदिवृद्धिः, सारयू अण्। यु इत्यस्य स्थाने व इति आदेशः निपातनवशात्। सारव अ भत्वात् वकारोत्तरवर्ति अकारः लुप्यते। सारव सारव सु अं पूर्वरूपं सारवम् इदं रूपं सिद्ध्यति। समीचीनम्। अग्रे कथयति। तत्र अग्रिमशब्दविषये कथयति। अग्रिमशब्दः अत्र निपातितः वर्तते। ऐक्ष्वाक इति शब्दः। तद्विषये कथयति। इक्ष्वाकोः अपत्यम् ऐक्ष्वाकः। समीचीनम्। इक्ष्वाकुः कश्चन, तस्य अपत्यम् ऐक्ष्वाकः। कथयति। जनपदशब्दात् क्षत्रियादञ्, जनपदशब्दात् क्षत्रिय इति सूत्रमेव अस्ति समग्रं। तेन सूत्रेण इक्ष्वाकुशब्दात् अञ् इति प्रत्ययः भवति। इक्ष्वाकु अ आदिवृद्धिः ऐक्ष्वाकु अ। कथयति। उकारलोपो निपात्यते। नाम ऐक्ष्वाकु इत्यत्र यः उकारः वर्तते ककारात् परः, तस्य लोपः अत्र निपात्यते। अतः ऐक्ष्वाक् अ मेलनेन ऐक्ष्वाक सुप्रत्यये सति ऐक्ष्वाकः इति रूपं सिद्ध्यति। कथयति। बहुत्वे तु तद्राजत्वात् लुक्, नाम बहुवचने तु तद्राजत्वात् लुक् भवति इति अपि अस्ति। अग्रे वक्ष्यते। तत्र अञ् एव न तिष्ठति। समीचीनम्। अञ् एव यदि न तिष्ठति तर्हि तत्र उकारलोपप्रसङ्गोऽपि न भवति। अतः तत्र तु बहुवचने तस्य उकारः तथैव तिष्ठति। ऐक्ष्वाकवः इति रूपं भवति। समीचीनं। तर्हि ऐक्ष्वाकः, ऐक्ष्वाकौ, ऐक्ष्वाकवः। नाम प्रथम एकवचने द्विवचने अकारान्तता भविष्यति, बहुवचने तु उकारान्तता एव भविष्यति। यतः बहुवचने सः प्रत्ययः एव न तिष्ठति। समीचीनम्। अग्रे कथयति। इक्ष्वाकुषु जनपदेषु भवः अपि ऐक्ष्वाकः इति। नाम इक्ष्वाकुषु इक्ष्वाकवः सन्ति ये जनपदाः, तेषु यः भवः सः अपि ऐक्ष्वाकः एव भवति। कोपधादृण् एतेन अण् इति प्रत्ययः भवति। एवं खलु? तत्र भवः इत्यस्मिन् अर्थे। समीचीनम्। अग्रे कथयति। उकारलोपश्च, नाम उकारस्य लोपः अपि भवति। अतः ऐक्ष्वाकः इति उदाहरणं तत्र भवति अस्मिन् अर्थे अपि इत्यर्थः। कथयति। सूत्रे ऐक्ष्वाक इत्यत्र अय अणन्तयोर्ग्रहणम् इति। नाम ऐक्ष्वाक इति यः शब्दः सूत्रे पठितः सः अयन्तः अपि अस्ति, अणन्तः अपि अस्ति। नाम ऐ प्रत्ययान्तः अपि सः अवगन्तव्यः, अण् प्रत्ययान्तः अपि अवगन्तव्यः। अपत्यार्थे तत्र उक्तं खलु उपरि इक्ष्वाकोः अपत्यम् ऐक्ष्वाकः। तत्र जनपदशब्दात् क्षत्रियादञ् इत्यनेन ऐ अवगन्तव्यः। एवं खलु? अपि च तत्र भवः इत्यस्मिन् अर्थे अणन्तता तस्य अवगन्तव्या। कथयति। बहुत्वे तद्राजत्वात् लुक्
अयः लुक् नाम तद्रा बहुवचने तद्राजत्वात् अयः एव लुक् भवति। अणस्तु नेति विशेषः नाम अणः तु लुक् तत्र न भवति। कुतः? तस्य तद्राजत्वाभावात् तद् अग्रे ज्ञास्यते। तद्राजसंज्ञाविषये किञ्चित् पूर्वं श्रुतमस्ति अस्माभिः, विशेषेण तु अग्रे ज्ञास्यते। एवं खलु इति ऐक्ष्वाकशब्दविषये विशेषः कश्चन अत्र उक्तः। समीचीनम्। इदानीं वयं तत्र अग्रिमशब्दस्य व्यवस्थां द्रक्ष्यामः। तत्र अग्रिमशब्दः दृश्यते, यद्यपि तत्र मैत्रेय इति शब्दः, परन्तु तद्विषये पश्चात् चर्चा करिष्यते। यतः वस्तुतः तदादाय एव अस्माभिः विचारः आरब्धः वर्तते। नाम मैत्रेयशब्दव्याजेनैव एतत् सूत्रमत्र उपस्थितं वर्तते। अतः यद्यपि उपान्तिमः मैत्रेयशब्दः, तथापि अन्ते वयं चर्चां करिष्यामः। ग्रन्थकारः अपि व्याख्याता अपि सर्वान्ते तद्विषये चर्चां करिष्यति। अधुना तावत् वयम् अन्तिमः शब्दः यः सूत्रस्य वर्तते हिरण्मय इति, तच्छब्दविषये चर्चां कुर्मः। तत्र किं किं निपातितम् इति तच्छब्दविषये अत्र चर्चा अस्माभिः करिष्यते। समीचीनम्। आम्, तर्हि कथयति हिरण्यस्य विकारः हिरण्मयः। समीचीनं। पश्यन्तु, हिरण्यशब्दः वर्तते, तस्य विकारः हिरण्मयः इति मयट् प्रत्ययः भवति। समीचीनं। मयट् प्रत्ययविधानम् अग्रे पठिष्यते। तर्हि तत्र नाम कथयति अग्रे मयटि। तत्र सूत्रं भवति मयड् विधायकं मयड् वैतयोर्भाषायामभक्ष्याच्छादनयोः इति। तेन मयट् भवति विकारार्थे। हिरण्यस्य विकारः हिरण्मयः। तर्हि का स्थितिः जाता? हिरण्यमय। प्रयोगः कः साधनीयः? हिरण्मय इति। किञ्चित् अत्र अवधानेन शृण्वन्तु। हिरण्यस्य विकारः हिरण्मयः, न तु हिरण्यमयः। हिरण्यमयः हिरण्मयः भेदः अस्ति। अतः हिरण्यस्य विकारः हिरण्मयः इति प्रयोगः साधनीयः। तर्हि का स्थितिः? हिरण्यमय। कथयति अग्रे मयटि। नाम मयट् प्रत्ययः मयटः मय इति अवशिष्यते। मयटि णकारात् मयटि णकाराद्यकारयोः लोपः। णकाराद्यकाराकारयोः लोपः इति। नाम हिरण्य इत्यत्र हिरण्यमय इत्यस्यां स्थितौ हिरण्य इत्यत्र नाम हिरण्य इत्यस्मिन् शब्दे णकारात् यकाराकारयोः नाम णकारात् परतः हिरण्य इत्यत्र णकारः दृश्यते खलु, तस्मात् परतः कः वर्तते? यकारः, तस्य इत्यर्थः। अपि च तस्मात् परतः कः दृश्यते? अकारः। एवं विभज्य इदं पदं पठनीयं। णकारात् यकाराकारयोः नाम यकारस्य अकारस्य च लोपः निपात्यते। तर्हि किमवशिष्टं? हिरण् एतावानेव भागः अवशिष्टः। हिरण्मय हिरण्मय। अतः अनयोः द्वयोः वर्णयोः लोपार्थम् अत्र निपातनं कृतम्। अतः हिरण्मय शब्दः सिद्धः भवति।
एवं खलु। एवञ्च अन्तिमः शब्दः अपि अत्र व्याख्यातः अभूत्। अग्रे कथयति इति युलोप इति इदानीं मैत्रेयशब्दविषये कथ्यते। एतानि निपात्यन्ते इति उक्त्वा ततः परम् इति युलोप इति। वयं तत्र यु इत्यस्य इयादेशपक्षये तु उदाहरणं साधितवन्तः स्मः, मैत्रेयिकया श्लाघते इति। परन्तु अपत्यार्थे ढे प्रत्यये परतस्तु तत्र विशिष्टा व्यवस्था एतेन सूत्रेण या अधुना उक्ता सा इदानीं निपातनवशात् ज्ञायमाना वर्तते। कथयति स्थितिः का आसीत् तां स्थितिं स्मारयन् अस्ति। मित्रयु एय इति स्थिते यु इत्यस्य लोपः निपातनादिति भावः, नाम तस्य लोपः एव भवति। कस्य? यु इत्यस्य। तर्हि किमवशिष्टं? मित्र एय। आदिवृद्धिः खलु भवति, यतः एय कस्य सकाशात् लब्धः? ढयः सकाशात्, अतः ञत्वात् आदिवृद्धिः। मैत्र एय भत्वात् त्र इत्यत्र विद्यमानः यः अ तस्य लोपः भवति। मैत्र एय मैत्रेय इति। मैत्रेय इत्यस्मात् सुप्रत्ययः सस्य ऋत्विसर्गे सति मैत्रेयः इति प्रयोगः सिद्ध्यति। मूले अग्रे स्त्रीलिङ्गस्थम् उदाहरणमपि प्रस्तौति, मैत्रेयी। तत्र कथयति व्याख्याता, मैत्रेयीति टिड्ढाणे इति ङीप्, टिड्ढाणे द्वयसजदग्न इत्यादिना सूत्रेण ङीप् इति प्रत्ययः भवति इत्यर्थः। समीचीनम्। इति एतावान् विशेषः दाण्डिनायन इति सूत्रे वर्तते। अपि च वस्तुतः अस्य प्रयोगस्य सम्बन्धः तु गृष्ट्यादिभ्यश्च इत्यनेन सह अपि वर्तते। केकयमित्रप्रलयानां यातिर्यः एतेन सह अपि दाण्डिनायन इत्यादिना सह तु अस्त्येव। समीचीनम्। एवञ्च तत्र एतावान् विशेषः अस्य सूत्रस्य इहैव भवति परिसमाप्तः। इदानीं वयं तत्र अग्रिमं सूत्रं पश्यामः। इदानीम् अपत्यार्थे विहितानां प्रत्ययानां अथवा गोत्रादिषु विहितानाम् अपत्यसंज्ञकानां प्रत्ययानाम् अथवा अपत्यार्थापन्नानां प्रत्ययानां लुक् व्यवस्था या उक्ता तत्र द्वितीयाध्यायस्य 4 पादे, तत्रत्यानि कानिचन सूत्राणि अवशिष्टानि यानि वर्तन्ते तानि अत्र व्याख्यास्यन्ते। ततः परं पुनः 4 प्रति आगमिष्यति ग्रन्थकारः। अधुना पुनः द्वितीयाध्यायं प्रति गच्छन्नस्ति। तत्र कथयति सूत्रमग्रे यस्कादिभ्यो गोत्रे इति। यस्कादिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं पदं भवति। गोत्रे गोत्रे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। एवं खलु। तत्र यस्क आदिः येषां ते यस्कादयः, यस्क आदिः येषां ते यस्कादयः तेभ्यः यस्कादिभ्यः इति बहुव्रीहिः भवति। एवं खलु। एतत् सूत्रं प्रति किं किम् अनुवर्तते इति वक्ष्यति अयमपि। अतः व्याख्यातुः क्रमानुसारं गच्छामः। ततः अपि पूर्वम् अस्माकं परम्परानुसारेण वयं यस्कादिगणे पठितान् शब्दान् सकृत् पारायणीकुर्मः, एकवारं शृणुमः। तत्र शब्दाः एवं वर्तन्ते। यस्क, लह्य,
द्रुह्य अयस्थूण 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 इति एकम् अयः स्थूण इति अपरम् ततश्च तृणकर्ण सदा मत्त कम्बलहार बहिर्योग कर्णाढक इत्यपि वर्तते। केचन तु कर्णाटकशब्दः अन्यत्र अस्ति, अयं कर्णाढक इति अस्ति। ततः पर्णाढक पिण्डिजङ्घ बकसस्थ बकसक्थ विश्री कुद्री अजबस्ति मित्रयु मित्रयु शब्दः अत्रापि पठितः वर्तते एवं किल। तदनन्तरं रक्षोमुख जङ्घारथ उत्कास कटुक मथक मन्थक पुष्करट् पुष्करसद् विषपुट उपरिमेखल क्रोष्टुकमान क्रोष्टुमान क्रोष्टुपाद क्रोष्टुमाय शीर्षमाय तदनन्तरं खरप पदक वर्षुक भलन्दन भडिल भण्डिल भडित भण्डित एते यस्कादयः। अस्तु, इदानीं सूत्रार्थविचारं कुर्मः, व्याख्यां प्रविशामः। कथयति नेदं सूत्रम् अपत्याधिकारस्थं। समीचीनं, नाम चातुर्थिकम् इदं सूत्रं नास्ति, नाम चतुर्थाध्याये इदं सूत्रं चतुर्थाध्यायस्य न। कथयति किन्तु द्वैतीयकं द्वितीये भवं द्वैतीयकं नाम द्वितीयाध्यायस्थम् इदं सूत्रं वर्तते इति कथयति। कथयति अग्रे अतः गोत्रशब्देन प्रवराध्यायप्रसिद्धमेव गोत्रमिह विवक्षितम् इति पूर्वम् अस्माभिः चर्चितमासीत् खलु। नाम अपत्याधिकारात् बहिर्भूतः यः गोत्रशब्दः तत्र सामान्येन तत्तद् ऋषिवंश्यानि सर्वाणि अपि अपत्यानि गृह्यन्ते, अथवा तत्तस्य यस्य गोत्रं विवक्षितं। अत्रि भरद्वाज भृगु वसिष्ठ कौण्डिन्य इत्यादि गोत्रत्वेन यत्र यत्र विधानं कृतं वर्तते तेषां सर्वेषामपि तत्र ग्रहणं भवति। तत्र अपत्यं पौत्रप्रभृतिगोत्रम् इति पारिभाषिकं गोत्रं तन्न भवति यत् अपत्याधिकारात् बहिर्भूतं भवति। अतः तदत्र स्मारयन्नस्ति आदौ एव, येन अग्रे उदाहरणेषु स्पष्टता स्यात्। एवं खलु। किम् उक्तवान्? अतः गोत्रशब्देन प्रसिद्धमेव गोत्रमत्र विवक्षितं। प्रवराध्यायविषये च पूर्वम् उक्तमेव। कथयति अपत्याधिकारादन्यत्र लौकिकमेव गोत्रं गृह्यते इति योनिलुक् स्त्रीपुंसाभ्याम् इत्यादिसूत्रभाष्ये सिद्धान्तितत्वात् इति। भाष्यकारः तत्र प्रमाणं तैः तथा भाष्यकारेण तथा सिद्धान्तितं वर्तते, प्रयोगगत अर्थञ्च दृष्ट्वा। प्रयोगगतम् अर्थञ्च दृष्ट्वा भवतु। एषा स्पष्टता कृता। इदानीम् अग्रे गच्छामः। तत्र द्वितीयाध्यायेपि चतुर्थपादस्य तत्र 63तमं सूत्रं भवति, अथवा 63 सूत्रं भवति। अग्रे कथयति णक्षत्रियार्षयितयोनिलुगणयोः इत्यतः लुगित्यनुवर्तते। समीचीनम्। अग्रे कथयति तद्राजस्य बहुषु तेनैव स्त्रियाम् इति सूत्रं तद्राजवर्जमनुवर्तते। नाम तस्मात् सूत्रात् तद्राजस्य इति नानुवर्तते, बहुषु
तेन एव स्त्रियाम् इति तु अनुवर्तते इति तदाह नाम सूत्रार्थं कथयति पश्यन्तु। एवं रीत्या अनुवृत्तिपदानि सर्वाणि सम्मील्य सूत्रार्थः इत्थम् अस्माकं पुरतः भवत्युपस्थितः। किं कथयति तत्र अवधानं कुर्वन्तु। एभ्यः नाम केभ्यः? यस्कादिगणे पठिताः ये शब्दाः तेभ्यः। कथयति अपत्यप्रत्ययस्य लुक् स्यात् तत्कृते बहुत्वे। नाम अपत्यप्रत्ययः यः वर्तते तस्य लुक् भवति। यदा बहुत्वं विवक्षितं भवति। नाम अपत्यप्रत्ययः यस्मिन् अर्थे नाम सः अपत्यप्रत्ययः यः भवति, नाम येभ्यः अपत्यप्रत्ययः नाम यस्कादिभ्यः अपत्यप्रत्ययः विधीयते खलु। तर्हि यस्कादीनां यस्कादिगणे पठितेभ्यः शब्देभ्यः अपत्यार्थे बहुत्वं यदि विवक्षितं तर्हि अपत्यार्थे सः प्रत्ययः न भवति, तस्य लुक् भवति। विधानं भवति परन्तु ततः अनन्तरं तस्य लुक् भवति इत्यर्थः। अग्रे कथयति न तु स्त्रियां, परन्तु स्त्रियाम् एषा व्यवस्था नास्ति। नाम एषः यः नियमः अस्माभिः पठ्यमानः वर्तते यस्कादिभ्यः गोत्रे, सः नियमः अथवा एषा व्यवस्था स्त्रीलिङ्गे न भवति इति। अतः एवं रीत्या सूत्रार्थः ज्ञातव्यः। सूत्रार्थः ज्ञातः। इदानीं वयम् उदाहरणेषु प्रवृत्तिं कुर्मः। व्याख्याता किं कथयति पश्यामः। तदाह एभ्योपत्यप्रत्ययस्येति उक्तं। मित्रयव इति पश्यन्तु, अतीव उत्तमम् अवसरं दृष्ट्वा महता चातुर्येण यस्कादिभ्यो गोत्रे इति सूत्रम् अत्र पठितवान्। यतः इतः पूर्वं मित्रयुशब्दस्य प्रसङ्गः प्रचलति एव खलु गृष्ट्यादिगणे पाठसामर्थ्यात्। स च शब्दः मित्रयुशब्दः यस्कादिगणे अपि पठितः। अतः तत्र बहुवचने अपत्यार्थकप्रत्ययस्य लुक् भवति। तत्र इति एतम् अवसरं दृष्ट्वा तत्र मित्रयुशब्दः यस्कादिगणे अपि पठितः। अतः मित्रयुशब्दस्य प्रसङ्गे एव एतस्य सूत्रस्य अत्र व्याख्यानम् आरब्धवान्। प्रयोगं पश्यन्तु। मित्रयवः इति खलु प्रयोगः। कथयति मित्रयोः अपि च मित्रयुशब्दः अस्माभिः गृष्ट्यादिगणे पठितः, यस्कादिगणे अपि पठितः एव। कथयति मित्रयोः अपत्यानि पुमांसः। बहूनि अपत्यानि विवक्षितानि पुल्लिङ्गस्थानि इति अर्थः भवति कस्य? मित्रयवः इत्यस्य। कथयति गृष्ट्याद् ढकः लुकि, गृष्ट्यादिभ्यश्च इत्यनेन ढग् विधीयते खलु, तस्य लुक् भवति। मित्रयुशब्दात् ढक् आयाति, परन्तु गृष्ट्यादिभ्यश्च इत्यनेन ढक् न ढञ विधीयते। अतः अत्र व्याख्याता भवतां पुस्तके यदि सम्यक् अस्ति तर्हि तु चिन्ता नास्ति, परन्तु मम पुस्तके अहं किञ्चित् अङ्कन्या सम्यक् कुर्वन्नस्मि। अत्र ढयो लुकि इति वक्तव्यं, यतः गृष्ट्यादिभ्यश्च इत्यनेन ढक् न विधीयते, ढञ् विधीयते। अनुबन्धभेदः अन्यः प्रत्ययः तु समानः। अनुबन्धभेदेन तत्र स्वरे विशेषः भवति, तावदेव। अस्तु, तर्हि गृष्ट्याद् ढयो लुकि आदिवृद्धिनिवृत्तिः, आदिवृद्धिनिवृत्तिः नाम आदिवृद्धेः निवृत्तिः भवति इत्यर्थः। तर्हि मित्रयु ढञ् बहुवचने विवक्षिते ढयः लुक्, अतः आदिवृद्धिरपि न भवति,
ढञ् न तिष्ठति यदि तर्हि आदिवृद्धिरपि न भवति। निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायेन। अतः गुरुशब्दस्य यतः प्रथमाविभक्तेः बहुवचने प्रयोगः भवति, गुरवः तद्वत् मित्रयवः, मित्रयुशब्दस्य प्रथमाविभक्तेः बहुवचने मित्रयवः इति प्रयोगः भवति। तर्हि एकवचने किं रूपं? मैत्रेयः, द्विवचने मैत्रेयौ, बहुवचने मैत्रेयव, क्षन्तव्यः, बहुवचने मित्रयवः एवं रूपं भवति। अर्थात् बहुवचने अस्य शब्दस्य उकारान्तता एव, अन्यत्र तु अकारान्तता। अकारान्तता सा च कथं भवति? दाण्डिनायन इत्यादि सूत्रे मैत्रेय इति शब्दनिपातनवशात्। समीचीनम्। इति कश्चन विशेषः। अन्येपि शब्दाः यस्कादिगणे ये पठिताः वर्तन्ते तेभ्यः अपि बहुवचने तत्र एषा व्यवस्था ज्ञातव्या खलु। बहुवचने यस्कशब्दात् यस्काः इत्येव भविष्यति। अत्र स्त्रीपक्षे उदाहरणं तु अत्र न दत्तं। यस्कस्य अपत्यं पुमान् यास्कः एकवचने, द्विवचने यास्कौ, बहुवचने यस्काः इति। तत्रापि यस्कस्य गोत्रापत्यम् इत्यस्मिन् अर्थे उच्यमानं वर्तते। एवं खलु। अत्र च गोत्रं लौकिकमेव इति उच्यते। एवं खलु। प्रायः ऋष्यण स्यादत्र, यस्कऋषेः अपत्यं यास्कः, तस्य बहुवचने लोपः भवति। यतः आद्यः शब्दः यस्क इति शब्दः वर्तते खलु। अतः किञ्चिदहं ग्रन्थे अनुक्तम् अपि विषयं भवद्भिः सह अत्र स्पष्टं कुर्वन्नस्मि। एवं किल। यस्कस्य अपत्यं पुमान्, यस्कः ऋषिः खलु, अतः ऋष्यण अत्र स्यात्, तेन यास्कः इति रूपं स्यात् एकवचने। प्रसिद्धः अस्ति, यास्कोऽपि प्रसिद्धः अस्ति। द्विवचने यास्कौ, बहुवचने तु तस्य लुक् भवति। अतः बहुवचने यस्काः इति। परन्तु अस्त्रियां, तेनैव स्त्रियाम् इति खलु उच्यते। अस्त्रियां नाम स्त्रियान्न। तर्हि स्त्रियां स्त्रीलिङ्गे तत्र एकवचने कः प्रयोगः? यास्की अणन्तत्वात् इयं। द्विवचने यास्क्यौ। बहुवचने लुक् न भवति। कुतः? यतः स्त्रीलिङ्गे एषा लुक् व्यवस्था नास्ति का यस्कादिभ्यो गोत्रे। अतः बहुवचने यास्क्यः इत्येव प्रयोगः भविष्यति, न तु यस्काः इति। अयम् अस्ति अत्र कश्चन विशेषः। अतः अस्त्रियाम् इत्यस्य प्रत्युदाहरणं तत्र मूले न चर्चितं, न च व्याख्यात्रा चर्चितं। नाम निषेधपक्षीये यद् उदाहरणं सम्भवति यास्क्यः इति, तद् अतिरिक्ततया स्पष्टतार्थं मया भवतां पुरतः अत्र उपस्थापितं। समीचीनम्। एवमेव अन्ये शब्दाः बहवः सन्ति यस्कादिगणे। सर्वेभ्यः शब्देभ्यः अस्माभिः बहुवचने तत्र प्रत्ययस्य, अपत्यप्रत्ययस्य लुक् ज्ञातव्यः। ते प्रयोगाः च साधनीयाः। यद्यपि सर्वेषामपि गणे पठितानां शब्दानां वाङ्मये उदाहरणं क्व इति तु अनुसन्धानस्य एकः विषयः वर्तते। परन्तु निश्चयेन एव तत्र सूत्रकारेण सूक्ष्मेक्षिकया एते शब्दाः सङ्कलिताः गणपाठकारेण। अतः निश्चयेन एव अत्र प्रयोगस्तु तेन लक्षितः, अतः एव तेषां व्याख्यानं कृतम्, अन्यथा कथम्। मित्राणि, अद्यतनपाठे तावत् एतावदेव। अग्रिमे पाठे वयं
अग्रिमं सूत्रं पठिष्यामः। अस्य पाठस्य अत्रैव उपसंहरणं मङ्गलपूर्वकं भवति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्य अस्य 28 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।